श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीसुन्दरकाण्डषोडशी। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः एष पदमन्वेष्टुं चारणाचरितेपति यथा राघवनिर्मुक्तः शरः श्वसनविक्रमः गच्छेत् तद्वद् गमिष्यामि लङ्कां रावणपालिताम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेन महात्मना। नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रय मानिलेभ्यो नमोऽस्तु चन्द्राग्रि मरुगणेभ्यः। पक्षी च शाकनिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतं वाचमुदीरयानः पुनः पुनश्चोदयतीव दुह्यष्टः। नमोऽस्तु वाचस्पतये सवज्रिणे स्वयंभुवे चैव हुताशनाय। अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा। वानरोऽहं महाभागे दूतो रामस्य धीमतः रामनामाङ्कितं चेदं पश्य देवाङ्गुलीयकं। त्वमस्मिन् कार्यनिर्वाहे प्रमाणं हरियूतप राघवस्त्वत्समारभ्यान्मयि यत्र परो भवेत्। त्वम् अस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमन् यत्र मास्ताय दुःखक्षयकरो भव। यथा च स महाबाहुर्मां तारयति राघवः अस्मात् दुःखाम्बुसम्रोधात् त्वं समादातुमर्हसि। अस्र विज्जयतां रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाविपालितः। दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिश्च प्रहरतः पादपैश्च सहस्रशः। दर्शयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्ध्वादौ गमिष्यामि मिषतां सर्वरक्षसां। तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवत्याः वशूरस्य तथा त्वमुपपादय। ततो मया वाग्भिर्दीनभाषिणी शिवाभिरिष्टाभिरभिप्रसादिता उवाह शान्तिं मम मैथिलात्मजा तवातिशोकेन तथातिपीडिता। इति श्रीसुन्दरकाण्डषोडशी समाप्ता।